प्रतिपदं संस्कृतं संस्कृत at every step. संवादस्थलं विमानतलस्य प्रतीक्षालयः. Place of conversation is the waiting room of an airport. केचन जनाः यात्रायाः आरम्भार्थं प्रतीक्षन्ते. Some people are waiting for the journey to begin. केचन सुखेन निद्रामग्नाः. Few are happily sleeping. केचन काफीपानस्य आनन्दम् अनुभवन्ति. Some are relishing the coffee. तत्र एका महोदया प्राप्नोति. A lady arrives there. सा उपविश्य किमपि पुस्तकं पठितुं प्रारभते. Having taken a seat, she starts to read a book. पुस्तकस्य मुखपृष्ठे संस्कृत सूक्ति संग्रह इति शीर्षकं वर्तते. On the front cover of the book, the title says Collection of Sanskrit Sayings. तद् दृष्ट्वा समीपस्थः कोऽपि महाजनः तया सह वक्तुं प्रारभते. Seeing that, a gentleman nearby starts conversing with her. महोदयः, अपि भवती संस्कृतं पाठयति? Do you teach Sanskrit? महोदया सस्मितं, न खलु? Not indeed. महोदयः, भवत्याः समीपे एतं सुभाषितसङ्ग्रहं दृष्ट्वा मया एवं चिन्तितम्. I thought so looking at the book you have. महोदया, ओह, यद्यपि संस्कृतं न पाठयामि तथापि अस्य पुस्तकस्य मम कार्यक्षेत्रेण सह सम्बन्धः अस्ति. Even though I do not teach Sanskrit, this book has a connection with the area of my profession. महोदयः, एवं? कस्मिन् क्षेत्रे कार्यरता भवती? I see. Which field are you working in? महोदया, अहं व्यवस्थापनप्रशिक्षिका रूपेण कार्यं करोमि. I work as a professor of management. मया अवगतं यद् रामायण, महाभारत, कीरतार्जुनीय, रघुवंश इत्यादिषु बहवः श्लोकाः सन्ति येषु व्यवस्थापनशास्त्रस्य मूलतत्त्वानि दृष्टान्तसहितानि निर्दिष्टानि. It was understood by me that in Ramayana, Mahabharata, Kiratarjuniya, Raghuvamsha, etc. there are many verses where the fundamentals of management science are indicated along with examples. अनेन काव्यमाध्यमेन विषयप्रवेशः सुगमः भवति. My medium of poetry, introduction to subject becomes simple. एषा पद्धतिः मया स्वीकृता, जनैरपि अभिमता. This method has been implemented by me and liked by people too. अतः मया पुनरेकवारं संस्कृतभाषायाः संस्कृतकाव्यादीनां च अध्ययनं प्रारब्धम्. अतः मया पुनरेकवारं संस्कृतभाषायाः संस्कृतकाव्यादीनां च अध्ययनं प्रारब्धम्. Hence, I started the study of Sanskrit language and Sanskrit epics once again. महोदयः, अहो आश्चर्यं! शालायाः अनन्तरं खण्डितं मम संस्कृताध्ययनम्. Amazing! My learning of Sanskrit was interrupted after school. Tadapi adhunaiva punah arabdham. I have started that again very recently. Mahodaya, katham? How is that? Mahodayah, vastutah aham वाणिज्यशाखायाः स्नातकः. Actually, I am a graduate of commerce. विधिशाखायाः पदवी अपि प्राप्ता मया. I have also obtained the degree of law. साम्प्रतं बहुराष्ट्रीयसंस्थायां विधिविमर्शकरूपेण कार्यं करोमि. Currently, I am working as a legal advisor in multinational company. तदनुसृत्य कौटिल्यम् अर्थशास्त्रं, याज्ञवल्क्यस्मृतिः इत्यादीनां ग्रन्थानाम् अध्ययनं सहायकरं भवेत् इति गुरुभिः उक्तम्. Consequently, mentors have said that studying texts like Kautilya's Arthashastra, Yajnavalkya Smriti, etc. will be beneficial. अतः अधुना अहं शास्त्रविषयकाणां संस्कृतग्रन्थानाम् अध्ययने यत्नं करोमि. This is why I am currently trying to study the Sanskrit treatises. स्यूतात् किमपि संस्कृतपुस्तकं दर्शयति. He shows some Sanskrit book from his bag. तयोः पृष्ठतः केचन युवकाः गोष्ठीषु रताः. Behind them, some youngsters were engaged in conversation. प्रसादः, समीरः, लीना तथा तनुजा इत्येतानि परस्पर मित्राणि. प्रसाद, समीर, लीना and Tanuja are mutual friends. तेषु अन्यतमः तत् पुस्तकं दृष्ट्वा महोदयम् उपगम्य वदति. One of them sees that book
goes near the gentleman and says, समीरः, महोदय, भवतोः संवादे संस्कृतस्य सन्दर्भः श्रुतः मया. Respected sir, I heard reference to Sanskrit in your conversation. भवानपि विश्वसंस्कृतपरिषन्निमित्तं विदेशं प्रस्थितः? Are you also living abroad for World Sanskrit Conference? महोदयः, न खलु, परं कीदृशी एषा विश्वसंस्कृतपरिषद्? अपि भवान् संस्कृतस्य छात्रः? No, but what is this World Sanskrit Conference? Are you a student of Sanskrit too? समीरः, आम्, अहम् IIT अर्थात् भारतीय प्रौद्योगिकी संस्थानम् इत्यत्र संगणक अभियांत्रिकी इति विषयस्य छात्रः. Yes, I am a student of computer engineering at IIT, that is Indian Institute of Technology. तत्र छात्राः संस्कृतमपि पठितुं शक्नुवन्ति. There students can study Sanskrit too. अष्टाध्यायी इति व्याकरणशास्त्रविषयकः ग्रन्थः पाठ्यते तत्र मानव्यविद्याविभागे. In humanities department there, अष्टाध्यायी, a treatise on Sanskrit grammar is taught. अहं संस्कृतव्याकरणं, संगणकशास्त्रं च इति विषयम् अधिकृत्य संशोधनं करोमि. My research is based on Sanskrit grammar and computer science. तद्विषयकं शोधनिबन्धं प्रस्तोतुम् अहं परिषदि निमन्त्रितः. I am invited in the conference to present my research paper on the same. महोदया, अहो आश्चर्यम्! तन्त्रज्ञानसंस्थायां संस्कृतस्य अध्ययनम्? Oh, what a surprise! Sanskrit learning in a technological institute? महोदयः, महाविद्यालये संस्कृताध्ययनं केवलं कलाशाखायाः छात्राः कुर्वन्ति इत्यासीत् मे मतिः. I thought only art students studied Sanskrit in college. समीरः, तिष्ठतु तावत्, तर्हि अवश्यं मेलयामि मे मित्राणि. एते सर्वेऽपि परिषदि सहभागिनः. Wait a minute, I shall definitely introduce you to my friends. They too are participants in the conference. प्रसादः, अग्रे आगत्य, नमस्ते, अहं रसायनशास्त्रस्य छात्रः. I am a student of chemistry. प्राचीनभारतीयरसायनशास्त्रम् इति मम संशोधनक्षेत्रम्. Ancient Indian chemistry is my field of research. तद्विषयकाः ग्रन्थाः संस्कृतभाषया लिखिताः. The books pertaining to that are written in Sanskrit language. शालायां यद् संस्कृताध्ययनं कृतं तस्य उपयुक्तताम् अहम् अधुना अवगच्छामि. Whatever Sanskrit we studied in school, I now realize the importance of that. लीना, अहमपि भाषाशास्त्रम् अधीत्य बेङ्गलूरु इत्यत्र सॉफ्टवेयर क्षेत्रे भारतीयभाषाविश्लेषिकारूपेण कार्यं करोमि. I have studied linguistics and now I am working in the field of software as an analyst for Indian languages. संस्कृतस्य ज्ञानम् आधुनिकभारतीयभाषाणां विश्लेषणे अतीव सहायकरं भवति इति मे अनुभवः. In my experience, knowledge of Sanskrit is extremely useful in analyzing Indian languages. तनुजा, पार्श्वनिवेदनम् इति मे व्यवसायः. Anchoring is my profession. संस्कृतश्लोकादीनां पठनेन शब्दोच्चारणस्य उत्तमः अभ्यासः भवति. Reading verses in Sanskrit is an excellent practice for pronunciation. तेन अभिनये, निवेदने च प्रभावः वर्धते. It increases the impact in acting and anchoring. साम्प्रतं कलाक्षेत्रे कार्यरताः अस्मासु केचन भरतमुनेः नाट्यशास्त्रस्य अध्ययनं कुर्वन्ति. Some of us who are currently engaged in the field of arts are studying नाट्यशास्त्र of Bharat Muni. समीरः, भो, भारतीयविद्यायाः नाम भारतीयतत्त्वज्ञान, योगशास्त्र, इतिहास, स्थापत्यादिशास्त्राणाम् अध्ययनाय विदेशेष्वपि नैके जनाः उत्सुकाः. Even many folks abroad are eager to study the systems of Indian knowledge, namely Indian philosophy, yoga, ancient history, architecture, etc. तदर्थं काश्चन दूरचित्रवाहिन्यः अपि सन्ति. For that, there are some television channels too. तत्र संस्कृततज्ञानाम् आवश्यकता वर्तते. Sanskrit experts are required for that. मम सुहृद् आशयसम्पादकरूपेण तत्र कार्यरतः. My friend is working there as a content editor. महोदय, अस्माभिः संस्कृतस्य अध्ययनं शालायां कृतं. We have studied Sanskrit in school. परं तस्य अनेन प्रकारेण उपयोजनं भवेदिति अस्माभिः नैव चिन्तितम्.
but we never thought it will be useful to us in such a manner. Mahodayah, Satyameva. Indeed, लीना यस्मिन् कस्मिन्नपि क्षेत्रे वयं वृत्त्यर्थं कार्यरताः स्याम तत्र संस्कृतज्ञानम् अस्मत्कृते विशेषार्हता भवति. The knowledge of Sanskrit becomes a special qualification for us in whichever field we are engaged for livelihood.